अस्मत्श्री गुरुचरणारविन्दाभ्यां नमो नमः। श्रीरामचन्द्रपरब्रह्मणे नमो नमः। चूडामणीकृतविदुः वलयीकृतवासुकिः भवो भवतु भव्याय लीलाताण्डवपण्डितः। अद्य अस्माकं चिन्तनविषयः त्वङ्मनः संयोगः ज्ञानसामान्ये कारणं वा न वा इति तदेव चर्चा इदानीं। ग्रन्थकारेण विश्वनाथपञ्चाननैः कारिकायामुक्तं त्वचः योगः मनसा ज्ञानकारणम्। मनसा सह त्वचः संयोगः ज्ञानस्य कारणम् इति उक्तमासीत्। एतावत्पर्यन्तं वयं किं वदामः स्म? तदा वदन् स्म इत्युक्ते आत्मनस्संयोगः इति वदामः खलु। इदानीं प्रथमवारं ग्रन्थकारेण एवम् उक्तमासीत्, त्वङ्मनस्संयोगः ज्ञानसामान्ये कारणम्। सन्देहः भवति, शङ्का तु भवत्येव खलु। तदा प्रश्नः उत्थाप्यते, किं तत्र प्रमाणम् इति प्रश्नः उत्थाप्यते चेत् सुषुप्तिकाले त्वचं त्यक्त्वा पुरीतति वर्तमानेन मनसा ज्ञान अजननम् इति ग्रन्थकारेण उक्तमासीत्। नैयायिकैः सिद्धान्तिभिः उक्तमासीत्। सुषुप्तिकाले मनः किं करोति? पुरीतनाड्यां प्रविशति। नाड्यां तु त्वक् नास्ति, त्वगिन्द्रियं तु सर्वशरीरवर्ती एव, किन्तु अन्तः नास्ति। अतः मनः यदि पुरीतनाड्यां वर्तते, तत्र मनसा सह त्वचः संयोगं वर्तते वा इति चेत् न वर्तते इति कारणादेव खलु। यद्यपि मनः बहिः पुरीतनाड्यां त्यक्त्वा आगच्छति चेत् मनः तदा त्वचा सह संयुक्तः भवितुम् अर्हति। तदा ज्ञानम् उत्पद्यते एव, यदा सर्वशरीरवर्ती। अतः तदा ज्ञानम् उत्पद्यते। यदा मनः पुरीतनाड्यां प्रविशति अन्तः, तदा अन्तः त्वचा सह मनसः संयोगः नास्ति, अतः तद् ज्ञानं न उत्पद्यते। तावदेव इति सिद्धान्तभिः उक्तं, ज्ञान अजननम् इति। तदा प्रश्नः एवं भवति, न सुषुप्तिकाले किं ज्ञानं भविष्यति? सुषुप्तिकाले किमपि ज्ञानं भविष्यति वा? न वा? यदि अनुभवरूपं वा स्मरणं वा? यदि भविष्यति चेत् अनुभवरूपं वा स्मरणरूपं वा? ज्ञानं किं स्वरूपं भवेत् तदा इत्युक्ते न आद्यः इत्युक्ते अनुभवरूपं तु नास्ति। किमर्थं नास्ति इत्युक्ते अनुभवसामग्री अभावः। अनुभवार्थं या सामग्री अपेक्षते, सर्वा सामग्री तत्र नास्ति, अतः अनुभवः तत्र नोत्पद्यते। अनुभवार्थं प्रत्यक्षादिकम् अपेक्षते खलु, प्रत्यक्षानुमानादिकम् अनुभवार्थम् अपेक्षते एव। तत्र किञ्चिदपि न भवति सुषुप्तिकाले, अतः अनुभवः न भवति, अनुभवज्ञानं तत्र नास्ति। तदा हि प्रत्यक्षं चक्षुरादीनां मनस्संयोगस्य हेतुत्वात् तदभावादेव न चाक्षुषादिप्रत्यक्षं। सम्यगेव उक्तं खलु। प्रत्यक्षं कदा भवति? चक्षुरादिना मनस्संयोगं भवति। यदि चक्षुषा सह, या श्रोत्रेण सह, या त्वगिन्द्रियेण सह, या रसनाया सह, या घ्राणेन्द्रियेण सह यदा मनसः संयोगः भवति, तदेव खलु चाक्षुषादिप्रत्यक्षम्। इत्युक्ते चाक्षुषप्रत्यक्षं, त्वाचप्रत्यक्षं, घ्राणजप्रत्यक्षं, रासनप्रत्यक्षम्, एतत् सर्वमपि भवेत्। तदा अतः प्रत्यक्षं चक्षु मनः एव संयोगेन नास्ति, मनः पुरीतनाड्यां वर्तते, तदा इन्द्रियाणां सह संयोगः तत्र नश्यति। तस्य संयोगः नास्ति इति कारणात् तत्र अनुभवः न भवति इति उक्तं। यदि ज्ञानादेरभावादेव भवतु, इन्द्रियेण सह तत्र मनसः संयोगः नास्ति, वयम् अङ्गीकुर्मः, किन्तु मनः अस्ति खलु। मनसप्रत्यक्षं भवितुम् अर्हति आत्मना सह। आत्मा सर्वदैव वर्तते, सर्वव्यापी आत्मा। आत्मा सह मनः तत्रापि संयुक्तः भवेत् इत्युक्ते ज्ञानादेः अभावादेव न मानसं प्रत्यक्षं। किञ्चिदपि ज्ञानं तत्र नास्ति। प्रत्यक्षज्ञानं वा, व्याप्तिज्ञानं वा, अनुमितिज्ञानं वा, उपमितिज्ञानं वा, शब्दज्ञानं वा, किञ्चिदपि ज्ञानमेव न भवति तत् सुषुप्तिकाले। यतः मनसा सह तेषां संयोगः, इन्द्रियाणां संयोगः नास्ति इति कारणात्। तदा मानसप्रत्यक्षं कथं भवति? तत्र सामग्री अपेक्षते खलु।
ज्ञानादिसामग्री नास्ति, ज्ञानं वा सुखं वा दुःखं वा किञ्चिदपि सामग्री तत्र नास्ति चेत् मानसप्रत्यक्षं कथं भवेत्? यदि ज्ञानाद्यभावे च आत्मनः न प्रत्यक्षं, ज्ञानादि अभावे च ज्ञानादिकं यदि आत्मसंयोगे किं प्रत्यक्षं भवति? ज्ञानं सुखं दुःखम् इच्छाकृतिः प्रयत्नः द्वेषः एतत् सर्वे खलु। अतः आत्मनः अपि ज्ञानादि अभावे किञ्चिदपि ज्ञानादि इत्युक्ते ज्ञानं वा सुखं वा दुःखं वा इच्छा वा कृतिः वा प्रयत्नः वा द्वेषः वा किञ्चिदपि तत्र न वर्तते चेत् आत्मनः प्रत्यक्षं कथं भवति? तत्र न भवति खलु। एवं व्याप्तिज्ञानाभावादेव अनुमितिः नास्ति। चाक्षुषादि प्रत्यक्षं तत्र न भवति, मनसः सह संयोगः नास्ति इति तत्र प्रत्यक्षज्ञानं तु निराकृतम् आसीत्। इदानीं किं वदन्ति? यदि सुषुप्तिकाले व्याप्तिज्ञानं भवति वा? तत्र न भवति। अतः व्याप्तिज्ञानं नास्ति चेत् अनुमितिः उत्पद्यते वा? अनुमितिरपि उत्पद्यते न शक्यते। सादृश्यज्ञानाभावात् न उपमितिः। तत्र सादृश्यभाव सादृश्यज्ञानम् उत्पद्यते वा? कमलमिव मुखम् इति एतत् सादृश्यं तदिव तदेव गवयः गोसदृशः इत्यादिकं सदृशवाक्यं तत्र सदृशज्ञानं सादृश्यज्ञानं वर्तते वा? न वर्तते सुषुप्त्यवस्थायाम्। अतः उपमितिः अपि न स्यात्। या सुषुप्त्यां पदज्ञानं वर्तते वा? पदज्ञानं नास्ति चेत् शाब्दबोधः अपि न भवेत्। अतः इति अनुभवसामग्री अभावात् न अनुभवस्य या सामग्री अपेक्षते तत्सर्वम् अत्र नास्ति। ज्ञानार्थं किम् अपेक्षते? अनुमितिः अपेक्षते नास्ति, प्रत्यक्षम् अपेक्षते नास्ति, उपमितिः अपेक्षते नास्ति, शाब्दबोधः अपेक्षते नास्ति, आत्मनः प्रत्यक्षादं ज्ञानादिकं ज्ञानसुखदुःखेच्छादिकम् अपेक्षते तदपि तत्र नास्ति। कथं भवति? तदा उक्ते इत्यनुभवसामग्री अभावात् न अनुभवः। तद् भवतु, अनुभवः न भवतु, स्मरणं भवतु खलु। इत्युक्ते उद्बोधकाभावात् च न स्मरणं। स्मरणार्थम् उद्बोधकता अपेक्षते। तत्र उद्बोधकार्थं किमपि नास्ति। उद्बोधक अभावात् तत्र स्मरणमपि भवितुम् अर्हति सुषुप्तिकाले। एवं न सुषुप्तिप्राक्कालोत्पन्न इच्छादि तत्सम्बन्धेन आत्मनस्य प्रत्यक्षत्वप्रसङ्गात् इति। सुषुप्तिकाल यदि क्षणव्यवहारं पश्यामः, प्रथमक्षणे वयं जागृतावस्थायां स्मः, अन्यदा स्वप्नावस्थायां स्मः, द्वितीयकाले सुषुप्त्यावस्थायां गच्छामः। यदि स्वप्नावस्थायां वा जागृतावस्थायां वा यदि ज्ञानम् उत्पद्यते, कदा? सुषुप्तेः प्राक्क्षणे, अव्यवहितपूर्व उत्तरक्षणे ज्ञानम् उत्पद्यते चेत् खलु ज्ञानं तस्मिन् समये सुषुप्तिः नास्ति, मनः पुरीतन्नाड्यां नास्ति, मनः बहिः अस्ति। तथा च तत्र ज्ञानम् उत्पद्यते वा न वा? प्राक्क्षणे, अव्यवहितपूर्वक्षणे यदि उत्पद्यते ज्ञानं क्षणद्वयं तिष्ठति, अपेक्षाबुद्धिं तु क्षणत्रयमपि तिष्ठति। तदा सुषुप्तिकालेपि द्वितीयक्षणे तावत् ज्ञानं वर्तते खलु। अतः तत्र प्रत्यक्षत्वप्रसङ्गं भवति खलु इति प्रश्नः। सुषुप्तिप्राक्कालमिति अव्यवहितपूर्व क्षणे तत्र काल उत्पन्न इच्छादिव्यक्ति, इच्छादि इत्युक्ते ज्ञानमेव तत्र इच्छादयः, तद्व्यक्ति तत्सम्बन्धेन इच्छादिकं तत्र वर्तते खलु। तदा तत्सम्बन्धेन आत्मनस्य प्रत्यक्षत्वप्रसङ्गात् आत्मनः तेन सम्बन्धः वर्तते इति कालात् तत्र आत्मनः अपि प्रत्यक्षं भवति खलु। यदि ज्ञानादिकं नास्ति इति वदामः चेदेव खलु आत्ममनस्संयोगे आत्मनः प्रत्यक्षं न स्यात् तत्र इति वदामः। किन्तु तत्र प्राक्क्षणे यदि ज्ञानं वर्तते, द्वितीयक्षणे सुषुप्तिक्षणेपि तत् ज्ञानं नश्यते, क्षणद्वयं तु तिष्ठति खलु ज्ञानं, तदा तु आत्मनः प्रत्यक्षं किमर्थं न स्यात्? अतः तत्सम्बन्धेन आत्मनस्य प्रत्यक्षत्वप्रसङ्गात् इत्युक्ते तद् अतीन्द्रियम्, अतः प्रत्यक्षं न भवति।
अतीन्द्रियत्वे मानाभावात् अतीन्द्रियत्वे अतीन्द्रियमिति वक्तुं किञ्चित् प्रमाणः अस्ति वा प्रमाणम् अस्ति वा सुषुप्तिप्राक्काले निर्विकल्पकमेव नियमेन जायते इत्यत्रापि प्रमाणः भवतु सुषुप्तिकाले ततः पूर्वं निर्विकल्पज्ञानं सप्रकारकं नास्ति निर्विकल्पकं निष्प्रकारकं ज्ञानं जायते प्रकारकमेव नास्ति किन्तु जायते इति वयं चिन्तयामः तदा तु सुषुप्त्यवस्थायां ज्ञानस्य कारणं न स्यात् इति तेषां मतं तदा सुषुप्तिप्राक्काले निर्विकल्पकमेव ज्ञानं नियमेन भवेत् इति किञ्चित् नियमः वर्तते एव मनुष्याणां जीवानां सुषुप्तिकालः भिन्नः कदापि सुषुप्तिः आगच्छति वयं न जानीमः अस्माकं यदि अग्रिमक्षणे सुषुप्तिः आगच्छति इति ज्ञानं नास्ति चेत् प्राक्षणे एव निर्विकल्पकं स्यात् किञ्चित् चिन्तयितुम् एव शक्नुमः तदा कर्तुं तदा व्यवस्था तु नास्ति खलु अतः पूर्वं सुषुप्तिकाले प्राक्षणे अव्यवहितपूर्वक्षणे निर्विकल्पकमेव नियमेन ज्ञानं जायते इत्यत्र किञ्चित् प्रमाणः वर्तते वा इति चेत् न तथा ज्ञानमात्रे त्वन्मनस्संयोगस्य यदि कारणत्वम् एतदपि प्रश्नः यदि ज्ञानमात्रे भवान् वदति त्वन्मनस्संयोगः कारणं यदि ज्ञानमात्रे तन् अथ च मनः संयोगस्य कारणत्वम् इति स्वीक्रियते चेत् तदा रासनचाक्षुषादिप्रत्यक्षकाले त्वाचप्रत्यक्षं स्यात् तदा यदा मनः पुरीतन्नाड्यां नास्ति बहिः वर्तते तदा मनसः रसनाया सह चक्षुषा सह त्वचा सह सर्वेण सह प्रत्यक्षं तत्र घ्राणेन सह संयोगः यदि भवति चेत् तत्तत् प्रत्यक्षं भवितुम् अर्हति तदा भवितुम् अर्हति चेत् सर्वदा त्वचः संयोगः एव तन्मनस्संयोगः एव ज्ञानस्य कारणं चेत् सर्वत्र त्वचः तत्र सर्वदा वर्तते एव सर्वदा त्वाचप्रत्यक्षमेव स्यात् तत्र चाक्षुषप्रत्यक्षं कथं भवेत् या रासनप्रत्यक्षं कथं भवेत् या श्रोत्रप्रत्यक्षं कथं भवेत् या घ्राणजप्रत्यक्षं कथं सिद्ध्यति इति प्रश्नः तदा विषयत्वक्संयोगस्य त्वङ्मनस्संयोगस्य च चत्वारि यतः तत्र त्वङ्मनस्संयोगः सर्वदा वर्तते यदि ज्ञानस्य कारणं त्वङ्मनस्संयोगः एव उच्यते मनसा सह त्वग् सर्वदा वर्तते तदेव कारणम् इति चेत् संयोगस्य त्वङ्मनस्संयोगस्य च चत्वारि विषयत्वक्संयोगः त्वचा सह विषयस्यापि संयोगः वर्तते एव खलु इत्युक्ते अतः सत्त्वात् त्वाचप्रत्यक्षमेव सर्वत्र सिद्ध्यति इति प्रश्नः तदा परस्परप्रतिबन्धात् एकमपि वा न स्यात् यदि सर्वदा त्वाचप्रत्यक्षमेव स्वीक्रियते चेत् अन्यप्रत्यक्षं किञ्चिदपि प्रत्यक्षमेव न भवति यदि वयं वदामः न चाक्षुषप्रत्यक्षं बलवत्तरं भवति अतः चाक्षुषप्रत्यक्षमेव स्यात् अत्र रासनप्रत्यक्षं बलवत्तरं भवति अतः रासनप्रत्यक्षमेव भवेत् इति यदि स्वीक्रियते चेत् यदि त्वाचप्रत्यक्ष रासनप्रत्यक्षयोर्मध्ये द्वयमपि बलवत्तरं भवेत् चेत् एकस्य एकं प्रतिबन्धकं भवेत् खलु तदा द्वयमपि न स्यात् एकस्य एकेन अन्यस्य प्रतिबन्धकत्वेन द्वयमपि न भवेत् द्वयमपि ज्ञानं न भवेत् त्वाचप्रत्यक्षज्ञानमपि न भवेत् रासनप्रत्यक्षज्ञानमपि न भवेत् खलु इत्युक्ते यदि वा ज्ञानं भवेत् द्वयोः ज्ञानं भवेत् चाक्षुषप्रत्यक्षज्ञानमपि भवेत् त्वाचप्रत्यक्षज्ञानमपि भवेत् अन्यदा परस्परप्रतिबन्धात् एकमपि ज्ञानं न भवेत् न चाक्षुषं प्रत्यक्षं न त्वाचप्रत्यक्षं भवेत् इति अत्र केचित् पूर्वोक्तयुक्त्वा त्वङ्मनोयोगस्य ज्ञानहेतुत्वे सिद्धे चाक्षुषादिसामग्र्या स्पर्शनादिप्रतिबन्धकत्वम् अनुभवानुरोधात् कल्प्यते इति केचन वदन्ति तदा वयं न स्वीकरणीयं यतः
त्वाच प्रत्यय सर्वदा त्वन्मनो योगस्य ज्ञानहेतुत्वे सिद्धे चाक्षुषादि सामग्र्या स्पार्शनादि प्रतिबंधकम् अनुभवानुरोधात् कल्पयति। किन्तु अनुभवे किं पश्यामः, यदि त्वचा सह मनः संयोगः वर्तते चेदपि चक्षुषा प्रत्यक्षं भवति वा न वा, घ्राणेन गन्धः स्वीकर्तुं शक्यते वा न वा, श्रोत्रेण शब्दः श्रूयते वा न वा, प्रत्यक्षं भवति वा न वा, सर्वैः इन्द्रियैः प्रत्यक्षं भवत्येव। एतत् तु अनुभवसिद्धम्, अनुभवानुरोधात् कल्प्यते तत्र। अतः तत्र तादृशप्रत्यक्षं भवेदेव। मनसा सह संयोगे त्वन्मनस्संयोगे सत्यपि येषाम् इन्द्रियाणां संयोगः बलवत्तरमिति वदतु किं वा वदतु, तत्र प्रत्यक्षं तु भवत्येव, अनुभवसिद्धः। तदपलपितुं निराकर्तुं न शक्यते अस्माभिः खलु। अतः अन्ये तु किं वदन्ति, सुषुप्ति अनिरोधात् चर्ममनस्संयोगस्य ज्ञानहेतुत्वं कल्प्यते। अन्ये वदन्ति न त्वन्मनस्संयोगः इति न वदामः, चर्ममनस्संयोगः इति। त्वचः अथ च चर्मणः कः भेदः वर्तते इति चेत् सर्वशरीरे यदि उपरि यद्दृश्यते तत् चर्मं भवति। चर्मणः अन्तः अतीन्द्रियरूपेण इन्द्रियरूपेण यद्वर्तते तत् त्वं भवति। त्वन्मनस्संयोगः एव खलु कारणं वदामः चेत्, यदि त्वन्मनस्संयोगे इन्द्रियादीनां बलवत्तरसंयोगात्, बलवत्तरं तत्र वर्तते इति कारणात् तेषां प्रत्यक्षं भवेत् इति स्वीकुर्मः चेत् सम्यक्। यदि न स्वीकुर्मः, अत्र चर्ममनस्संयोगः स्वीकुर्मः, अत्र त्वगिन्द्रियं नास्ति खलु, इन्द्रियं नास्ति खलु, चर्म तदस्ति। चर्ममनस्संयोगः यदा चर्म वर्तते तदा संयोगः वर्तते, तदा तु चाक्षुषप्रत्यक्षमपि भवेत्, रासनप्रत्यक्षमपि भवेत्, घ्राणजप्रत्यक्षमपि भवेत्, श्रोत्रप्रत्यक्षमपि भवेत्, सर्वप्रत्यक्षं भवत्येव, तदा स्वीकर्तुं शक्यते। अतः सुषुप्ति अनुरोधात् चर्ममनस्संयोगस्य ज्ञानहेतुत्वं कल्प्यते। तस्य ज्ञानहेतुत्वं चाक्षुषादिप्रत्यक्षकाले त्वन्मनस्संयोगाभावात् न स्पार्शनप्रत्यक्षमिति। अतः त्वन्मनस्संयोगः नास्ति खलु, अतः तत्र चाक्षुषादिप्रत्यक्षसमये स्पार्शनप्रत्यक्षं बलवत्तरमिति वक्तुं न शक्यते। यतः तत्र त्वन्मनस्संयोगः नास्ति। चर्ममनस्संयोगः इन्द्रियमेव नास्ति खलु, चर्ममनस्संयोगः एव अस्ति। यदिन्द्रियस्य प्रत्यक्षं येन विषयेण सह यदिन्द्रियं तत्र सन्निकर्षेण वर्तते तत् प्रत्यक्षं तु भवत्येव इति केचन वदन्ति। अतः यदि वा त्वन्मनस्संयोगः प्रत्यक्षे कारणम् इति वक्तुं शक्यते, त्वन्मनस्संयोगः ज्ञानसामान्ये ज्ञानमात्रे कारणम् इति वक्तुं शक्यते। अन्यदा चर्ममनस्संयोगः ज्ञानहेतुत्वं तत्र कल्प्यते चेदपि तत्र न कापि हानिः वर्तते इति नैयायिकानां मतं त्वन्मनस्संयोगस्य कारणत्वम् अथवा चर्ममनस्संयोगस्य कारणत्वं ज्ञानहेतु ज्ञानसामान्ये ज्ञानमात्रे कारणत्वम् इति स्वीक्रियते। धन्यवादाः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्।